मनशा देवी स्तत्रम् ॐ नमामि मनसां देवीं पद्मपत्र निवासिनीं च वरदां शर्वकामफलप्रदं भगवान् देवदेवेशो जगद्गोजाश्चो पावनं भवता स्तत्रं शर्वसुखप्रदं पद्दावतिं नमस्वामी पातालतालबाषिनीम् शर्परूपं शर्पकारं शर्पभरनभूषितं रक्तंबरधरं चैवो राजमुकुटो मण्डितं नमस्तश्वै जगद्धत्रै जगद्गुर्जे नमो नमः नमस्ते हरपुत्री च नमस्ते शिवपूजिते नागाधीपे नमस्तुभं नमस्ते विशहारिणि वैशेन कथितं चैतत् नारदेनो महात्मना अगस्तेन च कुत्सेन धीमता इदंस्तत्रं महाभाग पठद्वै मानवशदा भुज्यपत्रै शमालिखो बाहौ च धारयेदबोध जष नित्यम् पठिद्देवी तस्य व्याधि विनाशनम् सर्वसिद्धिप्रदं नित्यममायुररुगो मा भजते शर्वत नित्तं पुत्रो वन्मोदते सदा न सर्पादो भयमाप्नोति विजयस्तु पदे पदे इति श्रिपद्यपुराणे वैशजैमिनी संवादे मनसा देवी स्तत्रं समाप्तम्